ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृतिबन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टाविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टाविंशे पाठे तत्र सर्वादौ अस्माभिः अदो जग्धिर्ल्यप्तिकिति इति सूत्रे उदाहरणसिद्धिः जग्धः इत्यस्य उदाहरणस्य सिद्धिः झरोझरिसवर्ण इति सूत्रस्य प्रवृत्त्या कृता। तदनन्तरं मूले पूर्वं पठितं सूत्रम् आदिकर्मणिक्तः कर्तरि च इति स्मारितं। तस्य प्रकृतः कटन् सः प्रकृतः कटस्तेन इति उदाहरणद्वयं दृष्टं। तदनन्तरं क्षीधातोः विषये पुनः तत्र पूर्वं पठितं सूत्रं समारितं। निष्ठायामण्यदर्थे इति दीर्घः क्षियो दीर्घात् इति नत्वं प्रक्षीणः सः इति उदाहरणं तत्र दृष्टं। ततः वाक्रोशदैन्ययोः इति अग्रे सूत्रं पठितं। क्षियः निष्ठायां दीर्घः वा स्यात् आक्रोशे दैन्ये च इति अर्थः दृष्टः। क्षीणायुर्भव क्षितायुर्भव क्षीणोऽयं तपस्वी क्षितो वा इति उदाहरणानि तत्र दृष्टानि। ततः अग्रिमं सूत्रम् अस्माभिः पठितं। निनदीभ्यां स्नातेः कौशले इति आभ्यां स्नातेः सस्यशः स्यात् कौशले गम्ये इति अर्थः पठितः। निष्णातः शास्त्रेषु नद्यां स्नातीति नदीष्णः इति इमानि उदाहरणानि दृष्टानि। नदीष्ण इत्यत्र सुपी स्थः इति योगविभागेन कप्रत्ययः भवति इति तत्र उक्तम्। ततः सूत्रं प्रतिष्णातम् इति अग्रे उदाहरणम् अस्माभिः दृष्टं। प्रतेः स्नातेः षत्वं प्रतिष्णातं सूत्रं शुद्धमित्यर्थः। अन्यत्र प्रतिस्नातम् इति भवति इत्युक्तं। तदनन्तरं कपिष्ठलो गोत्रे इति सूत्रं पठितम्। अस्य उदाहरणं कपिष्ठलो नाम यस्य नाम षत्वविशेषः अत्र दृष्टः। कापिष्ठिलिः पुत्रः इति गोत्रे किं कपीनां स्थलं कपिस्थलं सम्यक्। तदनन्तरं विकुशमीपरिभ्यस्थलम् इति सूत्रं पठितम्। एभ्यः स्थलस्य सस्यशः स्यात् विष्ठलं कुष्ठलं शमिष्ठलं परिष्ठलम् इत्यादीनि उदाहरणानि तत्र पठितानि। ततः गत्यर्थाकर्मकश्लेषशींस्थासवसजनरुहजीर्यतिभ्यश्च इति अग्रिमं सूत्रं वयं पठितवन्तः। एभ्यः कर्तरिक्तः स्याद्भावकर्मणोश्च इति सूत्रस्य अस्य अर्थः दृष्टः। तत्र गङ्गां गतः गङ्गां प्राप्तः म्लानः सः लक्ष्मीम् आश्लिष्टः हरिः शेषम् अधिशयितः वैकुण्ठम् अधिष्ठितः शिवम् उपासितः हरिदिनम् उपोषितः रामम् अनुजातः गरुडम् आरूढः विश्वम् अनुजीर्णः एतानि उदाहरणानि दृष्टानि। तत्र अकर्मकत्वस्य ग्रहणे सत्यपि आसादीनां ग्रहणम् अकर्मकाणां ग्रहणं तत्र अधिशींस्थासां कर्म इत्यनेन अधि इत्यादि उपसर्गपूर्वकतया आसादिनां सकर्मकत्वे सति तत्र कर्तरिक्तप्रत्ययः अकर्मक ग्रहणेन न प्राप्तः भवति। अतः तदर्थम् आसादिनां ग्रहणं कृतं वर्तते इति प्रत्युदाहरणम् अस्माभिः तत्र इदं चिन्तनं व्याख्यां पुरस्कृत्य कृतं। पक्षे तु प्राप्ता गङ्गा तेन इत्यादीनि अपि उदाहरणानि भवन्ति इत्युक्तं। ततः तत्र तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति अग्रे अधिकरणे क्तप्रत्ययः अस्माभिः पठितः। एभ्यः अधिकरणे क्तः स्यात् नाम द्रव्यादिषु अर्थेषु विद्यमानेभ्यः धातुभ्यः इत्यर्थः। तत्र
चाद्यथा प्राप्तम् इत्युक्तं। द्रव्यं स्थैर्यम् इत्युक्तं। मुकुन्दस्यासितमिदम् इदं यातं रमापतेः भुक्तम् अनन्तस्य इति ऊचुर्वोऽप्यो दिदृक्षवः इति श्लोकेन उदाहरणं तत्र प्रस्तुतं द्रव्यार्थे। ततः तत्र उक्तं पक्षे आसेः कर्मकत्वात् कर्तरि भावे च आसितो मुकुन्दः आसितन्तेन गत्यर्थेभ्यः कर्तरि कर्मणि च अत्र उदाहरणं भवति अथवा उदाहरणानि भवन्ति। यथा रमापतिरिदं यातः तेनेदं यातं भुजेः कर्मणि अनन्तेन इदं भुक्तं। ततः कथं भुक्ताः ब्राह्मणाः इति भुक्तम् अस्ति येषामिति मत्वर्थीयेन अचा भुक्ताः ब्राह्मणाः इति प्रयोगः अपि साधयितुं शक्यते इति कश्चन विशेषः अस्माभिः एषु सूत्रेषु गते पाठे पठितः। अयम् अस्माकं क्रमे 28 पाठः प्रवृत्तः। एवम् अस्य पाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। आसितन्तेनेति भावे उदाहरणं गत्यर्थेभ्य इति तेषां सकर्मकतया कर्तरिकर्मणि चक्तः न तु भावे इत्यर्थः। लः कर्मणि च इत्यत्रादर्शनादिति भावः भुजेः कर्मणि इति। भक्षणार्थात् कर्मणिक्तः न तु भावे सकर्मकेभ्यो भावे प्रत्ययस्य लः कर्मणि इत्यत्रादर्शनात् नापि प्रत्यवधानार्थेभ्यः कर्तरि अनविधानादित्यर्थः। कथमिति भुजेः कर्तरिक्ता भावस्योक्तत्वादिति भावः समाधत्ते। भुक्तम् अस्ति येषाम् अत्र गत्यर्थेभ्यः भावेऽपि क्तप्रत्ययः अस्त्येव अविशेषात् अजर्यन्सङ्गतम् इति सूत्रे अनेकमन्यपदार्थ इति सूत्रे च भाष्ये गत्यर्थेभ्यो भावे तस्य अभ्युपगमाच्चेति शब्देन्दुशेखरे विस्तरः इति तत्र इमानि उदाहरणानि अस्माभिः पठितानि। एतावत् पर्यन्तः व्याख्यागतः भागः पठितः। अयम् अस्मत्क्रमे 28 पाठः पूर्वकृदन्तप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य 29 पाठः अथवा 29 पाठः आरब्धो भवति। तत्र अग्रे उच्यते व्याख्यायां प्रविशामः। इत्यधिकृत्येति पश्यन्तु मूले किं वर्तमाने इत्यधिकृत्य तत्र व्याख्याता कथयति वर्तमाने लट् इत्यतः मण्डूकप्लुत्या अनुवर्तमान इत्यर्थः। वस्तुतः वर्तमाने लट् अत्रैव पादे 23 सूत्रं भवति। समीचीनं। प्रकृते तु नाम ङीतः क्तः इति सूत्रं तु बहु अग्रे अस्ति। 87 सूत्रं भवति। अतः मण्डूकप्लुत्या ततः वर्तमाने इत्येतस्य अधिकारः अत्र स्वीक्रियते इति भावः। कथयति मण्डूकप्लुत्या अनुवर्तमाने इत्यर्थः। अपि च इत्यतः पूर्वम् अस्माभिः चतुर्थाध्यायस्थं सूत्रं पठितं किं क्तप्रत्ययविधायकं किं गत्यर्थः कर्मकर्षिषशीङ् इति। इदानीं क्तप्रत्ययविधानं वर्तमानार्थे तृतीयाध्यायस्य द्वितीयपादे अस्माभिः पठ्यमानं वर्तते। तर्हि अहं चिन्तयामि इदानीं पञ्चमी विधा एषा क्तप्रत्ययस्य पठ्यमाना वर्तते। आदौ तु निष्ठा, ततः आदिकर्मणि निष्ठावाच्या, ततः गत्यर्थः कर्मकर्षिषशीङ् स्थासवसनैव अधिकरणे क्तप्रत्ययः क्तौ अधिकरणे
कथं सूत्रम् आम् क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः ततः पूर्वं वस्तुतः गत्यर्थः कर्मश्लेषशिंस्थाः वसजनरूहजीरितेभ्यश्च तदनन्तरं क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः एतत् मनसि स्थापनीयम् अस्माभिः नाम आम् एते विधयः अस्माभिः तत्प्रत्ययसम्बद्धाः पठिताः इति समीचीनम् आम् तर्हि अग्रे व्याख्याता कथयति मण्डूकप्लुत्या अनुवर्तमान इत्यर्थः चानषादिनां सर्वकालतायाः भूते इति सूत्रे भाष्ये उक्तत्वादित्याहुः तत्र चानषादयः अपि सन्ति मध्ये चानषादिप्रत्ययविधायकाः ते तु सर्वकालेषु प्रयुज्यन्ते इति भाष्ये भूते इति सूत्रे भाष्ये उक्तत्वात् उक्तत्वात् किं नाम मण्डूकप्लुत्या प्रकृते वर्तमाने इति स्वीक्रियते मध्ये चानषादिविधानं यद्वर्तते ते तु सर्वकालिकाः भवन्ति नाम कस्मिंश्चित् लकारविशेषे एव ते विधीयन्ते क्षन्तव्यं कस्मिंश्चित् कालविशेषे एव ते विधीयन्ते इति नास्ति इति भावः सम्यक् तत्र उपेयिवा नैव एतत् ताच्छील्यवयोवचनशक्तिषु चानश् इति अस्ति सूत्रं तत्सूत्रं नीतः इति सूत्रात् पूर्वमेव अन्तर्भवति खलु वर्तमाने लटे सूत्रानन्तरं च अन्तर्भवति अतः तत्र वर्तमाने इत्येव सम्बध्यते इति नास्ति अतः तेषां तु सर्वकालता वर्तते इति भाष्ये उक्तं वर्तते इति आहुः इति कथयन्ति इति भावः अतः मण्डूकप्लुत्या अत्र वर्तमाने इति स्वीक्रियते इति व्याख्यातुः अभिप्रायः अस्तु इदानीम् अग्रे सूत्रं पठामः तत्र सूत्रं दृश्यते मूले व्याख्यायां च ञीतः इति तत्र ञिः इत् यस्य सः ञीत् तस्मात् ञीतः पञ्चम्यन्तम् इदं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति क्तः इति तु प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति तत्र व्याख्याता कथयति ञि इत् यस्य तस्मात् वर्तमानक्रियावृत्तेः क्तः इत्यर्थः अग्रे कथयति तयोरेव कृत्यक्तक्लर्थाः इति भावकर्मणोः एव भूते विहितः क्तः वर्तमाने न प्राप्नोति इति आरम्भः सम्यक् तत्र वर्तमाने क्तप्रत्ययविधानार्थम् एतत् सूत्रारम्भः इति भावः ञिक्षिदा क्षिण्णः ञिन्धि इद्धः इति उदाहरणद्वयं दत्तमस्ति ञिक्षिदा इति यः धातुः अव्यक्ते शब्दे अर्थे प्रयुज्यते सः ञीत् अपि अस्ति आदित् अपि अस्ति सम्यक् तत्र व्याख्याता कथयति आदितश्चेति नेट् नाम क्षिद इति अवशिष्यते क्षिदे तस्मात् क्तप्रत्ययः त आर्धधातुकसेडुबलादेः इत्यनेन तत्र इडागमः प्राप्तः भवति परन्तु तत्र अस्य क्तप्रत्ययस्य स्थाने नैव नाम इडागमः प्राप्तः भवति परन्तु आदितश्चैत्यनेन सः इडागमः निषिध्यते नेट् अतः क्षिद् त इत्यवस्थायां नी इति
नैव क्षिदत्त इत्यवस्थायाम् अर्धाभ्यां निष्ठातो नः पूर्वस्य च दः निष्ठातकारस्यापि नकारः धातुदकारस्यापि नकारः अतः क्षीण न ततः अट्कुमानं व्यवायेपि इत्यनेन प्रथमनकारस्य णत्वं भवति क्षीण न तदनन्तरं स्तोहष्टुनाष्टुः इति इष्टुत्वं भवति नाम निष्ठात् नकारः यः तस्य स्थानेपि इष्टुत्वद्वारा नकारः लभ्यते क्षिण्ण इति रूपं तत्र लब्धं भवति एवं खलु अग्रे इद्ध इन्धी इति मूले उक्तं खलु इन्धी दीप्ति देवनयोः अर्थयोः धातुः अस्माभिः पठितः तत्र कथयति श्वीदितः इति नेट् श्वीदितो निष्ठायां यतः ईदित् अस्ति धातुः अतः इडागमः न भवति अतः इद् क्त इद् ता समीचीनम् इद् अस्तु इन्ध् इति परन्तु अनिदितां हलुपदहायाः क्ङिति इत्यनेन नकारलोपः भवति इद् त ततः झषस्तोर्धोधः इत्यनेन सूत्रेण धकारः भवति निष्ठातकारस्य स्थाने इद् ध झलाञ्जर्जरि इत्यनेन पूर्वधकारस्य जष्ट्वेन दकारः भवति इद् ध इद्ध विभक्तिकार्ये कृते इद्धः इति प्रयोगः अत्र सिद्धः भवति समीचीनं तर्हि अत्र विहितः यः क्तप्रत्ययः सः वर्तमानार्थकः वर्तते वर्तमाने अर्थे तत्र विधीयते इति भावः सम्यक् अग्रे वर्तमाने क्तप्रत्ययविधायकं सूत्रान्तरमिदानीम् उच्यमानं वर्तते व्याख्याता इङ्गितं करोति मतिबुद्धि मूले पश्यामः चेत् सूत्रं दृश्यते मतिबुद्धिपूजार्थेभ्यश्च इत्यस्ति एवं खलु तत्र सूत्रे मतिबुद्धिपूजार्थेभ्यः इति पञ्चम्यन्तं पदं भवति च इति अव्ययपदं भवति अग्रे कथयति मतिः तत्र व्याख्याता विग्रहं कथयन् अस्ति मतिबुद्धिपूजा अर्थ येषाम् इति विग्रहः मतिबुद्धिपूजा इति अर्थः येषां केषां धातूनाम् एवं खलु तेभ्यः च व्याख्याता कथयति वर्तमाने क्तः इति शेषः नाम मूले सूत्रार्थः न उक्तः अस्माभिः द्रष्टव्यः ङीतः क्तः इत्यस्मात् क्त इति प्रत्ययः न वर्तते वर्तमाने इति तु मण्डूकप्रत्ययः अस्त्येव इत्युक्तम् अतः प्रकृते तदेव नाम सूत्रार्थः इत्थं ज्ञेयः मत्यर्थके मतिबुद्धिपूजार्थकेभ्यः धातुभ्यः क्तप्रत्ययः वर्तमाने भवति इति भावः व्याख्याता कथयति तयोरेव इति भावकर्मणोरेव नाम तयोरेव कृत्यक्तखलर्थाः नाम भावकर्मणोरेव भावे कर्मणि च सति वर्तमानार्थः तत्र अतिरिक्तः भवति इति भावः एवं खलु गतसूत्रे किमुक्तं तयोरेव कृत्यक्तखलर्थः इति भावकर्मणोरेव भूते विहितः क्तः वर्तमाने प्राप्नोति इति आरम्भः तर्हि नाम गतसूत्रेपि भावकर्मणोः विहितः क्तप्रत्ययः तत्र वर्तमाने भवति इति विशेषः अर्थान्तरमपि अत्र बुद्धौ स्थापनीयं
तर्हि पूर्वम् उदाहरणं साधितं खलु अस्माभिः विक्षण्णः नैव क्षिण्णः इद्धः कर्मणि क्तप्रत्ययः परन्तु वर्तमाने कालः तत्र वर्तमानः भूतः न यतः भूते पूर्वं क्तप्रत्ययः पठितः खलु तत्र भावकर्मार्थः भवति स्म परन्तु नाम भावकर्मार्थे सति कालः भूतः भवति स्म इदानीं प्रकृतभावकर्मार्थत्वे सति कालः वर्तमानः भवति वर्तमानः अत्र भवति इति अत्र अङ्गीकर्तव्यम् इति मन्तव्यम् अस्तु मूले उक्तं मतिरिहेच्छा मति अत्र इच्छा वर्तते नाम मतिशब्दस्य अत्र इच्छा इति अर्थः ग्राह्यः कुतः बुद्धेः पृथगुपादानात् नाम बुद्धि इत्यस्य शब्दस्य प्रकृते पृथग्ग्रहणं कृतं वर्तते तत्कारणात् अन्यथा मतिशब्दस्यापि बुद्धिः इत्येव अर्थः गृह्येत एवं खलु तर्हि तु प्रकृते द्विरुक्तिदोषः स्यात् अन्यतरस्य ग्रहणं न कर्तव्यम् अतः अत्र उच्यते मतिः इत्येतस्य बुद्धिः इति अर्थः न इच्छा इति अर्थः भवति बुद्धिग्रहणस्य पृथक् ग्रहणात् बुद्धिः इति शब्दस्य पृथक् ग्रहणात् पृथक् उपादानात् उपादानं नाम ग्रहणं समीचीनम् इति विशेषेण सिद्धान्तः अत्र कश्चन वर्तते अग्रे कथयति मतः मूले पश्यन्तु राज्ञां मतः इष्टः इति अस्ति तैरिष्यमाणः इत्यर्थः इति उच्यते कथयति इच्छार्थकात् मनेः इषेश्चक्तः राज्ञां मतः राज्ञाम् इष्टः इति अत्र उदाहरणमस्ति अस्य क्तान्तम् उदाहरणद्वयमस्ति मतः इति इष्टः इति च अपरं तदेव मूले व्याख्यात्रा तत्र उक्तं खलु इच्छार्थकात् मनेः इषेश्चक्तः तीषसः लुहुरिषः इति वेटकत्वात् यस्य विभाषयति नेट् एवं खलु क्व इष्टः इत्यत्र मनः इत्यत्र मतः इत्यत्रापि एवं खलु मत इत्यत्र नकारलोपः अपि द्रष्टव्यः अनुदात्तोपदेशवनतितनोत्यादिनामनुनासिकलोपो झलिकिङिति इत्यनेन सम्यक् नाम अनुनासिकस्य नकारस्य लोपः भवति अतः मत इति जायते इष्टः ततः धातुकः इषु इच्छायां व्याख्यात्रा तत्र उक्तमेव यस्य विभाषा इत्यनेन नेट् नाम प्रकृते इडागमः न भवति अतः ईषुत्त ष्टुत्वेन तकारस्य टकारे सति इष्ट विभक्तिकार्ये कृते इष्टः इति रूपं भवति राज्ञां मतः राज्ञाम् इष्टः नाम प्रकृते राजभिः अयं मतः अस्ति अयम् इष्टः अस्ति इति तत्र वर्तमानार्थः वर्तते अत्र भूतार्थः नास्ति यः मतः अस्ति सः प्रकृते कर्मभूतः वर्तते एवं खलु प्रकृते षष्ठी तु तस्य च वर्तमाने इति कारकप्रकरणे अस्माभिः पठिता वर्तते सा स्मर्तव्या सम्यक् अग्रे तैः इष्यमाणः इति वर्तमानपरवाक्यद्वारा अत्र उच्यमानं वर्तते तत्तु भवतु सम्यक् इदानीं मति बुद्ध्यर्थकात् धातोः
एतावता इच्छार्थकात् धातोः तु अस्माभिः उदाहरणद्वयं दृष्टं। राज्ञां मतः राज्ञाम् इष्टः, तैः इष्यमाणः इत्यर्थः इति उक्तमेव। इदानीं बुद्ध्यर्थकः धातुः स्वीक्रियमाणः अस्ति बुध धातुः, बुध अवगमने। बुद्धः क्तप्रत्ययः भवति, झषस्ततोर्धोधः इत्यनेन तकारस्य स्थाने धकारः भवति, पूर्वधकारस्य जष्टुं भवति, बुद्ध विभक्तिकार्यकृते बुद्धः इति सिद्ध्यति। ततः विदितः इति अस्ति अग्रे। मतिबुद्धिपूजार्थेभ्यः बुद्ध्यर्थकः एव धातुः अयमपि कः विद ज्ञाने। विदितः पूजार्थकः धातुः पूजी, पूजधातुः स्वीकृतः। सम्यक्। तस्मात् एतेन सूत्रेण वर्तमाने क्तप्रत्ययः अयं सेट् अस्ति, अतः इडागमः भवति। पूजितः अर्चितः, एवं खलु। अत्र अर्च धातुः भवति पूजार्थकः, अतः क्तप्रत्ययः वर्तमाने भवति। इति च सति अर्चितः इति रूपं सिद्धं भवति। ततः अग्रे कथ्यते चकारः अनुक्तसमुच्चयार्थः। मतिबुद्धिपूजार्थेभ्यश्च चकारः किमर्थं पठनीयः? मतिबुद्धिपूजार्थेभ्यः इत्येव खलु सूत्रं कर्तुं शक्यते इति चेत् अनुक्तसमुच्चयार्थः अयं चकारः प्रकृते भवति। तत्र उच्यते शीदितो रक्षित इति। तत्र मूले उक्तं खलु शीलितः रक्षितः क्षान्तः आकृष्टः जुष्टः इत्यादि व्याख्याता कथयति भाष्यश्लोकोऽयं कः शीलितो रक्षितः क्षान्तः आकृष्टः जुष्ट इत्यपि कथयति इत्यादि इत्यपि इत्यादि कथयति। आदिना रुष्टश्च रुषितश्चोभाव रुष्टश्च रुषितश्च उभौ अभिव्याहृत इत्यपि हृष्टतुष्टौ तथा क्रान्तस्तथोभौ संयतोद्यतौ कष्टं भविष्यति इत्याहुः अमृतः पूर्ववत् स्मृतः इति संग्रहः। नाम भाष्यस्य समग्रोऽपि श्लोकः अत्र पठितः वर्तते। कष्टशब्दः भविष्यति, अमृतशब्दः वर्तमाने इत्यर्थः। एवं खलु। मूले तु तत्र शीलितः रक्षितः क्षान्तः आकृष्टः जुष्टः एतेव शब्दाः दृश्यन्ते। तत्र शीलितः इत्यत्र तु शीलसमाधौ इति धातुः, रक्षितः इत्यत्र रक्षपालने, क्षान्तः इत्यत्र क्षमोषसहने, कृष इत्यत्र कृष्टः आकृष्टः इत्यत्र आङ् उपसर्गपूर्वकात् कृषधातोः क्तप्रत्ययः कृष्ट आह्वाने, जुष्ट इत्यत्र जुषी प्रतिसेवनयोः एभ्यः धातुभ्यः क्तप्रत्यये सति शीलितः रक्षितः क्षान्तः आकृष्टः जुष्टः इत्यादयः प्रयोगाः वर्तन्ते। समग्रश्लोकस्तु व्याख्यात्रा पठित एव। रुष्टश्च रोषितश्चोभावभिव्याहृत इत्यपि एवं खलु। रुष्टश्च रोषितश्च उभौ इति स्यात् वा। अभिव्याहृत इत्यपि हृष्टतुष्टौ तथा क्रान्तस्तथोभौ एवम् उभौ एव अस्ति तत्र पूर्वं तथोभौ संयतोद्यतौ कष्टं भविष्यति इत्याहुः अमृतः पूर्ववत् स्मृतः। सम्यक्। तदेव समग्रश्लोकः भाष्यस्थः व्याख्यात्रा पठितः। तत्र नाम सूत्रे तु मत्यर्थकेभ्यः बुद्ध्यर्थकेभ्यः पूजार्थकेभ्य एव धातुभ्यः
क्तप्रत्ययस्तत्र उच्यते। परन्तु एते धातवः ये सन्ति यथा क्षीलसमाधौ, रक्षपालने, क्षमूषसहने इत्यादयः, एतेषां तु मतिबुद्धिपूजार्थेषु अन्तर्भावः न भवति। अतः एभ्यः अपि वर्तमाने क्तप्रत्ययः दृश्यते। अयम् अनुक्तः, सूत्रकारण अनुक्तः, तस्यापि समुच्चया नाम सूत्रकारण साक्षात् अनुक्ताः एते अर्थाः, तथापि येषाम् अर्थानाम् अनुक्तसमुच्चयः प्रकृते क्रियते। नाम अनुक्तानाम् अत्र समुच्चयः, समावेशः उदाहरणद्वारा क्रियते इति भावः। अस्तु, अस्मिन् भाष्यश्लोके व्याख्यात्रा किमुक्तं? कष्टशब्दः भविष्यति, नाम कष्टशब्दः भविष्यत्यर्थे, अमृतशब्दः वर्तमाने, अमृतशब्दस्तु वर्तमानार्थे वर्तते इति एषः कथयन् अस्ति। इदमपि नाम कष्टशब्दस्य भविष्यत्यर्थोऽपि कदाचित् चकारग्रहणसामर्थ्यादेव व्याख्यात्रा प्रतिपाद्यमानः वर्तते वहाः इति भाति। रुष्टरुषित च उभौ ततः श्लोके अभिव्याहृत, तदनन्तरं हृष्ट, तुष्ट, आक्रान्त, संयत, उद्यत, कष्टं भविष्यति इत्याहुः अमृतः पूर्वत् श्लोके एव अस्ति खलु, कष्टं भविष्यति इत्याहुः, कष्टं तु भविष्यति काले इति, अमृतः पूर्वत् स्मृतः, अमृतशब्दस्तु पूर्वत् नाम वर्तमाने एव भवति। अस्मिन् श्लोके भाष्यश्लोके क्तान्तेषु कष्टशब्दस्य भविष्यति क्तप्रत्ययः अस्ति इति आहुः इति कथयन्ति विद्वांसः। अमृतशब्दस्तु वर्तमाने पूर्वदेव भवति इति अत्र उक्तम्। समीचीनम्। अस्तु, इति अयं विशेषः अस्मिन् सूत्रे भवति। वर्तमाने क्तप्रत्ययः एतेन सूत्रेण अस्माभिः पठितः। अधुना अग्रिमं सूत्रं पठनीयम्। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। नपुंसके भावे क्तः इति। तत्र नपुंसके इति सप्तम्यन्तं पदं भवति। भावे इत्यपि सप्तम्यन्तं, क्तः इति प्रथमान्तं च भवति। समीचीनम्। तत्र इदं सूत्रं तृतीयपादस्थम्। इतः पूर्वं सूत्रम् अस्माभिः पठितं द्वितीयपादस्थम्, इदं तु तृतीयपादस्थं सूत्रं भवति। प्रकृते धातोः प्रत्ययः परश्च एतेव अधिकारः, अन्यत् विशेषेण अत्र किमपि अनुवर्तते इति नास्ति। सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। व्याख्याता कथयति कालसामान्ये इति मूले सूत्रार्थः द्रष्टव्यः। क्लीबत्वविशिष्टे भावे कालसामान्ये क्तः स्यात्। सम्यक्। तत्र कथयति कालसामान्ये इति अस्य वर्तमानाद्यधिकारानन्तरभावादिति भावः। वर्तमाने वा भविष्यति वा भूते वा एवं रीत्या अत्र एतादृशेषु अधिकारेषु नाम कालविधायके कस्मिंश्चित् अधिकारे इदं सूत्रं नास्ति इति भावः। अतः प्रकृते कालसामान्यार्थः उच्यते। नाम कालसामान्ये क्तः स्यात्, क्तप्रत्ययो भवति इति उच्यते। सम्यक्। ततः अग्रे कथयति अकर्मकेभ्यः एव नपुंसके भावे क्तः न तु सकर्मकात् इति णेरध्ययने वृत्तमिति सूत्रभाष्यकैयटयोः स्पष्टं तद्धनयन् अकर्मकेभ्य एव उदाहरति जल्पितमित्यादि। मूले पश्यन्तु जल्पितम् इत्यस्ति। जल्पव्यक्तायां वाचि। ततः किमुदाहृतं मूले? शयितं हसितम्।
सम्यक्। तदेव कालसामान्यार्थः अयम् आरम्भः। अत्र वर्तमाने एव इति न, भविष्यत्येव इति न, भूते एव इति न, सन्दर्भानुसारं कालनिश्चयः कर्तव्यः। एवं खलु? मया जल्पितं, मया ह्यः जल्पितं, मया अधुना जल्पितं, मया जल्पितं भविष्यति। भविष्यतः अर्थेपि कस्मिंश्चिदपि काले अयं प्रयोक्तुं शक्यते प्रत्ययः इति भावः। समीचीनं। व्याख्यातः गतं भुक्तम् इत्यादौ तु अविवक्षितकर्मकत्वात् अकर्मकत्वं बोध्यम्, खलु? तेन गतं तेन भुक्तम् इत्यादिषु। अत एव गतं हंसस्य भुक्तम् ओदनस्य इत्यादौ शेषत्वविवक्षया षष्ठीति दिक्। समीचीनम्। इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति सुयजोर्मनिप् इति। तत्र सुयजोः इति षष्ठीविभक्तिः वर्तते। व्याख्यातः कथयति पञ्चम्यर्थे षष्ठी। तृतीयाध्यायस्य द्वितीयपादं प्रति पुनः आगतवान् ग्रन्थकारः। अस्तु, तर्हि आम्, ङुनिप् इति प्रथमान्तम्। इदानीं भिन्नः प्रत्ययः आरब्धः वर्तते। क्तप्रत्यये प्रपञ्चनं सद्यः सम्पन्नं वर्तते, अग्रे पुनः आगमिष्यति वा इति द्रष्टव्यं, विशेषेण क्वचित् उच्येत। तर्हि एकवारम् आवर्तनं कुर्मः। निष्ठा इत्यनेन पठितः भूते क्तप्रत्ययः, तथा आदिकर्मणि निष्ठावाच्या इति पठितं, ततः गत्यर्थः कर्मकर्षलिषशींस्थासवसजनरूहजिरितिभ्यश्च इत्यनेन इति पठितं, ततः क्तौधिकरणे द्रव्यगतिप्रत्यवसानार्थेभ्यः इति पठितं। तदनन्तरं वर्तमाने क्तप्रत्ययः पठितः, ञीतः क्तः। समीचीनं। मतिबुद्धिपूजार्थेभ्यश्च इति। ततः कालसामान्ये नपुंसके भावे क्तः इति क्तप्रत्ययः पठितः। एतद् विविधेषु पादेषु तृतीयाध्याये अयं प्रत्ययः पठितः। इदानीं प्रत्ययः परिवर्तितः अस्ति। सुयजोर्ङुनिप् इति ङुनिप् इति अस्ति। अस्तु, सुयजोः इति षष्ठ्यन्तमुक्तं, पञ्चम्यर्थे एषा षष्ठी अस्ति इत्युक्तं। ङुनिप् इति तु प्रथमान्तं भवति। सुश्च यज् च सुयजौ तयोः सुयजोः इति अत्र पञ्चम्यर्थे एषा षष्ठी भवति। सम्यक्। ततः अग्रे पश्यामः। कथयति व्याख्याता कथयति सुनोतेर्यजेश्च ङुनिप् इत्यर्थः। मूले उक्तवान् खलु, सुनोतेर्यजेश्च ङुनिप् स्यात् भूते। एवं खलु? भूते इति अधिकारे इदं सूत्रं पठितं वर्तते। अयम् अधिकारः पूर्वं पठितः अस्माभिः। सम्यक्। कथयति अस्य भूताधिकारस्थत्वादिति भावः, नाम अस्य सूत्रस्य भूताधिकारस्थत्वं वर्तते। भूताधिकारे इदं सूत्रं भवति इति भावः। सम्यक्। तत्र उदाह्रियते सुत्वा सुत्वानौ, यज्वा यज्वानौ। सम्यक्। तर्हि सुत्वा इत्यत्र शून्य अभिषवे इति धातुः भवति, नाम तद् स्वादिस्थः।
सुयजोर् इत्यनेन ङनिप् इति प्रत्ययो भवति। कृतप्रत्ययः खलु, अतः कर्तरि अयं प्रत्ययः। सु ङनिप् इत्येतस्य वन् इति अवशिष्यते। ङकारस्य इति संज्ञा, पकारस्य अपि संज्ञा, तदेव व्याख्यातकथने अस्ति। ङनिपि ङपावितौ इकार उच्चारणार्थः ङित्वान् न गुणः, ङित्वात् गुणस्तु न भवति इत्युच्यते। एवं खलु। अतः तत्र सु वन् इति स्थितिः लभ्यते। ततः ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः क्रियते। सु तु वन्, सुत्वन्। विभक्तिकार्ये कृते राजन् इत्यस्य यथा रूपाणि तद्वत् सुत्वा, सुत्वानौ, सुत्वानः इत्यादीनि रूपाणि भवन्ति। एवमेव यज्वा तत्र सुत्वा, सुत्वानौ, द्विवचने सुत्वानौ इति रूपं दत्तमस्ति। तानि रूपाणि राजानौ इत्यादिवदेव सन्ति, विशेषो नास्ति। यज्वा, यज्वानौ, तर्हि यज् धातोः यज देवपूजासङ्गतिकरणदानेषु इति भवति धातुः। अस्मात् धातोः तत्र मुनिप्रत्ययः वन् इति अवशिष्यते। अतः प्रकृते यज्वन्, यज्वन् इति शब्दः सिद्धः भवति। राजन् शब्दवत् रूपाणि यज्वा, यज्वानौ, यज्वानः इति अत्र भवति। एतावानेव विशेषः अस्य सूत्रस्य एतत् सूत्रे भवति। त्रिकर्तरि ङनिप् इति प्रत्ययः अस्माभिः पठितः। कर्तरि परन्तु भूते, अर्थः तत्र भूतार्थः एव भवति। अग्रिमं सूत्रम् इदानीं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। जीर्यते रत्रम् इत्यस्ति। तत्र जीर्यतेः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः अत्रन् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। भूते धातोः प्रत्ययः परश्चैते अनुवर्तते। व्याख्याता कथयति भूते इत्येव। मूले उक्तवान् खलु, सूत्रार्थं मूले स्पष्टत्वान्नोक्तं। व्याख्याता कथयति भूतार्थवृत्तेः जृ धातोः अत्रन् स्यात् इत्यर्थः। जृ वयोहानौ इति धातुः पूर्वं पठितः खलु, सः अत्र अवगन्तव्यः। अत्रन् इत्यस्ति खलु, तत्र व्याख्याता कथयति ऋकारनकारौ इतौ। अत्रन् इत्यत्र नकारः अपि च ऋवर्णः यः अस्ति तयोः इति संज्ञा भवति। अत् इति अवशिष्यते। तदेव कथयति अत् प्रत्ययः अवशिष्यते। किमुदाहरीते? जरन्, जरन्तौ, जरन्तः। जरन्निति कथयति उगित्वान् नुम्। एवं खलु। प्रकृते अत्रन्निति उगित्वं भजते खलु, यतः ऋवर्णस्य तत्र इति संज्ञा कृता इति कृत्वा उगित्वात् तत्र नुं भवति। समीचीनम्। ततः जरन् जर अत् जरत् इति भवति खलु। तर्हि कथं जरन् इति जातः प्रयोगः? तदेव उगित्वान् नुम् इति उक्तवान् खलु। परन्तु सूत्रं किम् इति चेत् उगितजां सर्वनामस्थाने धातोः जरनतस हल्ङ्यादिनसोर्लोपः अपि च संयोगान्तस्य लोपः इत्यनेन तकारस्यापि लोपः जरन्, जरन्तौ, जरन्तः इत्यादयः प्रयोगाः भवन्ति। व्याख्याता कथयति जीर्ण इति। मूले पश्यन्तु किं वासरूपन्यायेन निष्ठापि जीर्णः, जीर्णवान्,
एवं खलु। तर्हि वासरूपन्यायेन चेत् सुयजोः निष्ठा कुतो न गतसूत्रे। यतः इदं जीर्यते रत्रिन् इति साक्षात् अव्यवहितम् अग्रिममेव सूत्रमस्ति खलु। अस्तु, व्याख्याता कृते ऋत इद्धातोः इति रपरत्वं हरि च इति दीर्घः निष्ठानत्वं जीर्णः जीर्णवान्। अस्तु, सोऽयं विषयः स्पष्टः एव अस्ति। यतः तद् वासरूपविधिः प्रवर्तते एव खलु। अस्मिन् धात्वधिकारे तत्र उत्सर्गस्य अपवादः विकल्पेन भवति इति। ङुनिप् इति अपवादः अस्ति तर्हि विकल्पेन अपवादः स्यात्। एवमेव अतृन् इति अपवादः अस्ति तर्हि विकल्पेन अपवादः स्यात्। तर्हि ङुनिपः पक्षे अपि भूते उदाहरणम् उदाहर्तव्यं नोदाहृतवान् पश्यामः। कश्चन विशेषः अग्रे स्यात् वा इति द्रक्ष्यामः। समीचीनम्। अस्तु, अधुना अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते, छन्दसि लिट्। एवं खलु। साक्षात् अव्यवहितम् अग्रिममेव सूत्रं वर्तते। छन्दसि इति सप्तम्यन्तं भवति, लिट् इति प्रथमान्तं भवति। भूते धातोः प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते। भूते इत्यस्य अधिकारः क्व यावत् इति अस्माभिः पूर्वं पठितमेव अस्ति। तत्र छन्दः नाम वेदः। छन्दसि विषये गम्यमाने भूते लिट् प्रत्ययः भवति, लिट् लकारः भवति इति भावः। सम्यक्। किमर्थमिदमुच्यमानमस्ति इति चेत् अग्रिमसूत्रद्वयं पठित्वा ज्ञास्यते। अग्रिमं सूत्रं वर्तते, लिटः कानज्वा। लिटः इति षष्ठ्यन्तं, कानज् इति प्रथमान्तं, वा इति अव्ययम्। लिटः स्थाने कानच् इति आदेशः विकल्पेन भवति। तर्हि लिडेव अत्र भूतार्थे विहितः वर्तते खलु। छन्दसि लिट्, भूतकाले लिट् लकारः छन्दसि विधीयते। तस्य लिटः स्थाने कानच् प्रत्ययः यः भवति सः अपि भूते एव, परन्तु विकल्पेन भवति। एवं खलु। इति सद्यः भवतु, विशेषः कश्चन चेत् अग्रे वक्ष्यत एव। अस्तु, अग्रे साक्षात् अग्रिमं सूत्रं पठ्यते। क्वसुश्च। क्वसुः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। लिटः कानजवा इत्यतः वा इत्यनुवर्तते। सम्यक्। अर्थः कः? लिटः स्थाने क्वसु इति आदेशः भवति विकल्पेन। तर्हि एकस्मिन् पक्षे कानच्, अपरस्मिन् पक्षे क्वसुः इति आदेशः स्यात् लिटः स्थाने। सम्यक्। व्याख्याता कथयति, त्रीणीमानि सूत्राणि, नाम इमानि त्रीणि सूत्राणि वर्तन्ते। अत्र प्रथमसूत्रे भूते इत्यनुवृत्तिम् अभिप्रेत्य व्याचष्टे भूतसामान्ये छन्दसि लिट् इति मूले उक्तवान् खलु। इह भूतसामान्ये छन्दसि लिट् कथयति अग्रे। अनद्यतनपरोक्षत्वं छन्दसि न विवक्षितमिति भावः। भूतसामान्ये एव। लिटः कानजवा इति द्वितीयं सूत्रं। तत्र छन्दसि इति अनुवर्तते भूते इति च। छन्दसि भूते लिटः कानजादेशः स्यादित्यर्थः इति द्वितीयस्य अर्थः उक्तः। अग्रे कथयति, लिट् ग्रहणं लिण्मात्रस्य ग्रहणार्थं। लिट् ग्रहणं प्रकृते लिट् मात्रस्य ग्रहणार्थं। तेन परोक्षे लिट् इति यो लिट् विहितः तस्यापि ग्रहणार्थः। नाम लिट् ग्रहणं लिट् मात्रस्य ग्रहणार्थं, तेन परोक्षे लिट् यः लिट् विहितः तस्यापि ग्रहणार्थः। अन्यथा
अन्यतरस्य विधिर्वा अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति न्यायेन प्रकृतस्य एव लिटः ग्रहणं स्यादिति वृत्तौ स्पष्टं। वा ग्रहणं तु पक्षे लिटः श्रवणार्थं। वासरूपविधिः लादेशेषु नेति ज्ञापनार्थं वा। लादेशेषु वासरूपविधिर्न प्रवर्तते इति ज्ञापनार्थं वा ग्रहणं। लिटः कानज्वा इत्यत्र बहवः कथयति। तत्प्रयोजनं तु भाषा सदवस इत्यत्र अनुपदमेव वक्ष्यते, नाम अग्रे। क्वसुश्च इति तृतीयं सूत्रं। छन्दसि भूते लिटः क्वसुश्च आदेशः स्यादित्यर्थः। एवं खलु। तर्हि एकमेव सूत्रं खलु कर्तव्यं। सूत्रद्वयं किमर्थं रचितवान्, योगविभागं किमर्थं कृतवान् इति चेत् अग्रे कथयति। योगविभागस्तु उत्तरसूत्रे क्वसोरेव अनुवृत्त्यर्थः। इतः अग्रे यत् सूत्रं पठिष्यते तत्र क्वसुः इत्यस्यैव अनुवर्तनं भवतु। किम् अग्रिमं सूत्रं? भाषायां सदपसश्रुवः इत्यस्ति। पठिष्यते अत्रैव प्रकरणे अग्रे पठिष्यते। सम्यक् कथयति। इमौ कानच् क्वसू आदेशौ छान्दसौ इति अत्रैव भाष्यकैयटयोः स्पष्टं। तदाह तस्येत्यादि त्रिमुनिमतम् इत्यन्तं। मूले पठनीयम्। नाम तत्र उक्तं खलु इह भूतसामान्य छन्दसि लिट् तस्य विधीयमानौ क्वसु कानचावपि छान्दसौ इति त्रिमुनिमतं कवयस्तु बहुलं प्रयुञ्जते इति अग्रे वक्ष्यते। कथयति। विभाषापूर्वाणः वराणाभ्याम् इति सूत्रभाष्ये तु पपुष आगतं पपिवद्द्रप्यम् इति प्रयुक्तं। तेन लोकेऽपि क्वचित् क्वसोः साधुत्वं सूचितं। तदाह कवयस्त्विति। कवयस्तु बहुलं प्रयुञ्जते, नाम बहुलं पुरस्कृत्य प्रयुञ्जते। कृतो बहुलमित्युच्यते खलु। बहुलग्रहणसामर्थ्यात् नाम तद् लोकेऽपि क्वचित् प्रयोगः अस्य तत्र अनयोः दृश्यते इति भावः। एवं खलु। तर्हि एतत् सूत्रत्रयं पठितं। तर्हि अस्माभिः इदानीम् अग्रे उदाहरणं द्रष्टव्यं वर्तते। व्याख्याता अग्रे कथयति। तस्थिवांसमिति उदाहरणं कथयन्नस्ति। मूले उक्तवान् खलु किम्। तन्तस्थिवांसं नगरोपकण्ठे इति कस्यचित् कवेः प्रयोगः वर्तते। कथयति। स्थाधातोः लिटः क्वसुः। स्था क्वस् क्वसु, तस्य क्वसु इत्येतस्य वस् इति अवशिष्यते खलु। तत्र प्रथमाविभक्तेः एकवचने तस्थिवान् इति रूपं सिद्धं भवति। तत्र वस्तुतः द्वितीयविभक्तेः एकवचनमिदं वर्तते। तस्थिवांसं नगरोपकण्ठे इति तदेव व्याख्याता कथयति। द्वितीयैकवचने अत्वसन्तस्य जाधातोः इति दीर्घः उगित्वान्नुम्। अत्र सर्वादौ तावत् नाम प्रक्रियां यदि पश्यामः, स्था धातुः क्वसु इति भवति। आदौ तु स्था धातुः लिट् भवति छन्दसि। लिट् सम्यक्। लिटः स्थाने तद् स्था धातोः लिटः क्वसु, नाम स्था धातुः लिट् विहितः, लिटः स्थाने क्वसु भवति। वस् इति अवशिष्यते। स्था वस्। ततः धातोः द्वित्वं लिट् धातोरनभ्यासस्य। स्था स्था वस्। ततः तत्र हलादिशेषः। तत्र शर्पूर्वाः खयः इति भवेत् खलु। था स्था वस् अभ्यासकार्यम् अभ्यासचर्त्वं। ता स्था वस्। ततः प्रकृते अभ्यासह्रस्वः त स्था वस्। त स्था वस् इत्यवस्थायां गुमास्था गापाजाहाति सामहलि इत्यनेन इत्वं भवेत् वा?
तस्थिवस् तस्थिवस् सम्यक् तद् व्याख्यात्र ततः अग्रे उच्यमानमस्ति द्वितीयैकवचने तस्थिवस् इति सिद्धं खलु द्वितीयैकवचने अत्वसन्तस्य दीर्घः तस्थिवास् सुप्रत्ययः उवित्वान्नुं तस्थिवा न स एवं खलु तस्थिवा न स सुप्रत्ययः अम् तस्थिवांस् तस्थिवांसम् एवमत्र प्रक्रिया ज्ञातव्या कविप्रयोगः अत्र उक्तः वर्तते अग्रे कः प्रयोगः अधिजग्मुषः एवं खलु कथयति व्याख्यातः अधिपूर्वात् गमेः लिटः क्सुः गम् क्षन्तव्यः क्वसुः गम् क्वसु क्वसु इत्येतस्य वस् अवशिष्यते गम् वस् गमः न इति उपधालोपः परन्तु तत्र धातोः द्वित्वम् अधिपूर्वकत्वात् एवं खलु गम गम वस् गम वस् जगम वस् ततः धातोः सम्प्रसारणं क्षन्तव्यः सम्प्रसारणविषयः नास्ति खलु सत्यं सम्प्रसारणविषयोऽपि अस्ति सद्यः वयम् एतावता अधि जगम वस् एतावत् पर्यन्तं वस् नाम अत्र प्रत्ययः अस्ति क्वसुः इति कथयति शसि वसोः सम्प्रसारणं सम्यक् वस् इत्येतस्य सम्प्रसारणं पूर्वरूपं जग्म उस् तदेव पूर्वरूपं षत्वं जग्म उष् शस शसः अस् अवशिष्यते जग्मुष् जग्म उष् अस् जग्मुषस् सस्य रुत्वविसर्गे सति जग्मुषः इति प्रयोगः सिद्धः भवति समीचीनं श्रेयांसि सर्वाण्यधिजग्मुषस्ते इत्यादि नाम एतत् सर्वमपि प्रपञ्चनं प्रकृते कवयः क्वचित् क्वसु प्रत्ययान्तानि रूपाणि प्रयुञ्जते तदर्थम् इदम् उदाहृतम् अत्र नाम एतत् सर्वं छान्दसमपि प्रपञ्चनम् अत्र उपस्थापितमिति भावः कानजन्तम् उदाहरणं तु सद्यः न दत्तम् अग्निञ्चिक्यानः सोमं सुषुवाणः इति तत्र उदाहरणानि काशिकायां दृश्यन्ते अयं कदाचित् कानजन्तानि उदाहरणानि तत्र कदाचित् वैदिकप्रकरणे वदेत् अनैव अग्रे उच्यमानानि सन्ति आगमिष्यन्ति पश्यामः अग्रिमं सूत्रं तदर्थं पठनीयं भविष्यति तत्र कश्चन विशेषः वक्ष्यते क्वस्वन्तम् उदाहरणद्वयं तस्थिवांसमिति द्वितीयान्तं द्वितीयाविभक्त्यन्तम् अधिजग्मुषः इति द्वितीयाविभक्तेः बहुवचनान्तम् इदम् उदाहरणम् उक्तम् सम्यक् इति विशिष्टा काचित् व्यवस्था वर्तते यद्यपि क्वसुकानचावपि छान्दसौ इति त्रिमुनिमतं त्रयाणां मुनीनां मते तु एतत् सर्वं छान्दसमेव परन्तु कवीनां क्वचित् काव्येषु लोके अपि क्वस्वन्तानि कानजन्तानि च उदाहरणानि दृश्यन्ते इति कृत्वा प्रकृतप्रकरणे पूर्वकृतन्तप्रकरणे छान्दसान्यपि एतानि सूत्राणि अत्र त्रीणि सूत्राणि पठितानि इति भावः समीचीनम् अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे एव पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च
पूर्वकृदन्तप्रकरणस्य अस्य अस्माकं क्रमे नवविंश एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।